श्रुतवान् किं रेकार्डिङ्ग् श्रुतं वा श्रुतवान् प्रेषितवान् अपि मित्राणि प्रेषितवान् जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमृतां यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि परं पूर्णं सत्यं सच्चिदानन्दस्वरूपं धीमहि ध्यायेम स च सत्यः जगतः कर्ता जन्मादि अस्य यतः तं सत्यं परं धीमहि इति अन्वयः यतः यस्य परमात्मनः सकाशात् अस्य प्रमाणप्रमितस्य नगनाकादेः अथवा नगसागरादेः जन्मादि उत्पत्त्यादि भवति तं तादृशं जगत्कर्तारं जगज्जन्मादिकारणं सत्यं परं धीमहि जगत्कर्ता कर्तुः परमात्मनः एकत्वविषये किं प्रमाणम् इति चेत् अन्वयात् वेदः वक्ति एको दधार भुवनानि विश्वा इत्यादि श्रुतिः प्रमाणम् अन्वयो नाम वेदः इत्यर्थः अनुसृत्य अयः ज्ञानं यस्मात् भवति तादृशः अन्वयः नाम वेदः ननु वेदे हिरण्यगर्भादि भिन्नभिन्नाः कर्तारः श्रूयन्ते खलु इति चेत् पुनः अन्वयात् इति तन्त्रेण उपात्तः शब्दः तन्त्रो नाम तन्त्रम् इत्यस्य अर्थः सकृदुच्चरितम् अनेकोपकारकं तत् तन्त्रम् एकवारम् उच्चरितं परन्तु अनेकवारम् अर्थं ददाति अन्वयात् नाम तत्तुसमन्वयात् इति सूत्रोक्तसमन्वयः समन्वयो नाम उपक्रम उपसंहारौ अभ्यासः अपूर्वता फलम् अर्थवादः उपपत्ति च अर्थवादोपपत्ति च लिङ्गं तात्पर्यनिर्णये वेदस्य कुत्र तात्पर्यम् इति निर्णयः अन्वयात् भवति समन्वयात् भवति समन्वयो नाम कथम् आरब्धः कथम् उपसंहारो जातः इत्यादि पर्यालोचनम् तादृशपर्यालोचनेन यदि पश्यामः तत्र हिरण्यगर्भरुद्रादि सर्वशब्दवाच्यत्वम् एकस्य वर्तते सः एक एव सत्यनामा वर्तते स एव नारायणशब्देन अभिधीयते सा एव समुद्रान्तशायी वर्तते सः अस्य जगतः जन्मादिकर्ता इति सिद्ध्यति अन्वयात् न केवलं श्रुतेः जगतः जन्मादिकर्ता परमात्मा सिद्ध्यति इतरतश्च नाम अनन्तरं योगिप्रत्यक्षात् एवम् अनुमानादिप्रमाणादपि परमात्मा सिद्ध्यति जगत्कर्तृत्वेन सिद्ध्यति इति एतावत्पर्यन्तं ह्यः पाठितम् आसीत् अद्य तु अर्थेष्वभिज्ञस्वराट् इति शब्दः अस्माभिः ज्ञातव्यः अयं परमात्मा जगज्जन्मादिकर्ता सः सर्वज्ञः अर्थेषु अभिज्ञः अर्थेषु सर्वविषयेषु अर्थो नाम यः ज्ञानस्य विषयः सः अर्थः यदि घटं पश्यामः तर्हि घटः अत्र अर्थः अर्थोभिधेयरी वस्तु प्रयोजननिवृत्तिषु इति कोशः अर्थशब्दः अनेकार्थः अत्र अर्थो नाम वस्तु इत्यर्थः अत्र अर्थशब्देन अभिधेयः ग्राह्यः नाम वस्तुग्राह्यम् अर्थेषु नाम वस्तुविषयेषु अभिज्ञः अभितः जानाति अभितः नाम पूर्णतया जानाति सर्वविषयं सर्वेषु अर्थेषु अयम् अभिज्ञः वर्तते अर्थेषु अभिज्ञः इति कथं सिद्धं यतः अस्य जन्मादि अतः अयम् अर्थेषु अभिज्ञः एकः घटस्य कर्ता वर्तते चेत् सः घटस्य विषये सर्वं विषयं जानाति इत्यर्थः यस्य ईदृशी एव मृत्तिका घटार्थम् अपेक्षिता यदि कृष्णवर्णोपेतमृत्तिका भवति तया घटनिर्माणं कर्तुं न शक्यते एतादृशमृत्तिका एव अपेक्षिता इति मृत्तिकाविषये ज्ञानम् अपेक्षितं
तत्रापि मृत्तिकायाः एतावदेव जलं स्थापनीयं, जलं स्थापयित्वा दिवसत्रयपर्यन्तं तथैव स्थापनीयं। तदा तु तत्र कश्चन स्नेहभावः तस्मिन् मृदि, तस्यां मृदि भवति। तदनन्तरम् अयं मृत्पिण्डं स्वीकृत्य चक्रे संस्थाप्य चक्रस्य भ्रमणकाले घटः निष्पादनीयः। एवं एतस्य सर्वस्य ज्ञानं यदि तस्य नास्ति, सः घटस्य निष्पादयिता न भवति खलु। तथा च तस्य कर्ता इत्युक्ते तद्विषये पूर्णं ज्ञानम् अस्य अस्ति इत्यर्थः। अयं तु सकलस्य अस्य जगतः कर्ता इत्युक्ते सर्वस्यापि विषये अस्य ज्ञानं वर्तते इत्यर्थः। अतः यः सर्वकर्ता सः सर्वज्ञः सिद्ध्यति। तथा च येन सर्वकर्तृत्वेन ईश्वरः सिद्ध्यति, तेनैव सर्वकर्तृत्वेन सर्वविषयकज्ञानवत्वम् अपि तस्य सिद्ध्यति। अतः अयम् अर्थेष्वभिज्ञः इति शब्दः भगवती सर्वज्ञत्वं वक्ति। अयं न केवलं जगज्जन्मादिकर्ता, न केवलम् आगमादिवेद्यः, अयं सर्वज्ञत्वेन आगमादिवेद्यः। यः सर्वज्ञः स सर्वविद्यस्य ज्ञानमयं तपः इत्यादि श्रुतिषु अयं सर्वज्ञः इति उच्यते। इदमेव उच्यते अर्थेष्वभिज्ञः इति। अपि च अयं स्वराट् नाम अयं जगतः सर्वस्य नियामकः वर्तते, जगतः कर्ता वर्तते। एतस्यापि कर्ता अन्यः वर्तते वा इति पुनः शङ्का भवति। तद्यथा घटस्य कर्ता कः इति पृष्टे कुलालः इति निश्चयः। कुलालस्य कर्ता कः इत्युक्ते तस्य पिता इति, तस्य पितुः कर्ता कः इत्युक्ते तस्य पितामहः। एवं रीत्या अस्य जगतः कर्ता कः इत्युक्ते अयं नारायणः सत्यः। तस्य सत्यस्य कर्ता अन्यः अस्ति वा? अयं सत्यः सर्वस्य नियामकः, तस्य सत्यस्यापि नियामकः अन्यः अस्ति वा इति शङ्का जायते। तत्र उच्यते स्वराट्, एतस्य राजा अन्यः नास्ति, अयं स्वयमेव राजते इति स्वराट्। अयं स्वयं राजा नाम अन्य अनधीनः स्वतन्त्रः। स्वराट् नाम स्वतन्त्रः। अयं स्वच्छन्दतया अथवा स्वातन्त्र्येण सर्वतन्त्रस्वतन्त्रः सन् जगतः सृष्टिलयादिकं सर्वं करोति। अस्य व्याख्यातारः अन्यमपि अर्थं वदन्ति। स्वराट् नाम स्वप्रकाशः इत्यर्थः। राजृदीप्तौ धातुः, राजृदीप्तौ राजते नाम प्रकाशते इत्यर्थः। स्वयमेव राजते नाम स्वयं प्रकाशते इत्यर्थः। किमर्थम् अयं शब्दः अत्र आगतः इति चेत् पूर्वं किमुक्तम् अर्थेष्वभिज्ञः इत्युक्तम्। अयं सर्वविषयकज्ञानवान् इति। सर्वविषयकज्ञानम् अस्य अस्ति चेत् कथं ग्रन्थाध्ययनेन ज्ञानम् आगतं वा? अन्यः कश्चन गुरुः येनं किम् उपदिदेश अथवा गुरोः उपदेशात् एषः सर्वं ज्ञातवान् वा, अथवा अनुमानात् तर्कात् सर्वं ज्ञातवान् वा? कथम् एतस्य सर्वविषयकज्ञानमस्ति इति चेत् तत्र उत्तरं स्वराट् इति। स्वप्रकाशः। अन्यस्मात् कारणात् एतस्य ज्ञानं न भवति। अयं स्वतः ज्ञानवान्, स्वयं नाम स्वरूपभूतया प्रज्ञया अयं सर्वज्ञः। अयं ज्ञानरूपः। परमात्मा तावत् ज्ञानस्वरूपः, चिन्मय। तच्च ज्ञानम् आत्मस्वरूपभूतं यज्ञानं तत् सर्वविषयकं। तस्य सर्वविषयकत्वे किञ्चित् प्रमाणं नास्ति। नाम एतेन प्रमाणेन एतस्य ग्रन्थस्य अध्ययनेन सः सर्वं ज्ञातवान् इति नास्ति। तस्य ज्ञानं सर्वदा सर्वविषयम्। अयमेव ज्ञानस्वरूपः। ज्ञानस्वरूपस्य तस्य सर्वोऽपि विषयः। अस्माकं तु पुरतः विद्यमानस्य विषयस्य ज्ञानम् आगच्छति, पृष्ठतः विद्यमानस्य ज्ञानं नागच्छति, अथवा तत्र विद्यमानस्य ज्ञानं भवति। तस्य किञ्चित् आच्छादनं क्रियते चेत् तस्य अन्तःस्थितम् अस्माभिः न ज्ञायते। परन्तु परमात्मा सर्वव्यापी सर्वान्तर्गतः। अतः तस्य कोऽपि प्रतिबन्धः नास्ति। ज्ञानविषये प्रतिबन्धः कोऽपि नास्ति। सर्वान्तर्गतः सन् सर्वबहिः विद्यमानः सन् अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः। अन्तर्व्याप्य बहिश्च व्याप्य सर्वं पश्यति इति सर्वविषयकज्ञानवान्। तत्र सर्वविषयकज्ञाने निमित्तं किञ्चित् नास्ति। एतेन कारणेन सर्वज्ञः। इदानीं कालिदासः कुमारसम्भवविषये ज्ञानी वर्तते। तत्र किं कारणमिति चेत् स्कान्दपुराणम् अधीतवान्। तथा च अयं स्वराट् न
स्कान्दपुराणात् राजते एषः एतद्विषये। एवं रघुवंशविषये सः सर्वविषयकं ज्ञानवान्। रघुवंशविषये कथं ज्ञातवान्? वाल्मीकेः सकाशात् ज्ञातवान्। परमात्मा सर्वं ज्ञातवान् चेत् अन्यस्मात् किञ्चित् ग्रन्थाध्ययनात् किं ज्ञातवान्? न, स्वराट् स्वयमेव राजते, तस्य ज्ञानमेव सर्वविषयम् इति स्वराट् इति शब्दस्य अर्थः। अर्थेष्वभिज्ञः स्वराट्। स्वराट् इत्यस्य विग्रहवाक्यं किं? स्वयमेव राजते इति स्वराट्। राजते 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 राजेते राजन्ते राजसे राजेथे राजध्वे राजे राजावहे राजामहे इति राजृधातोः लटि रूपं वर्तते। स्वराट् इत्यत्र राज शब्द राजृधातोः क्विपि प्रत्यये सति स्वराट् इति रूपं निष्पद्यते। स्वम् इति शब्दः राजृधातुः राट् इति भवति। जकारान्तः पुल्लिङ्गः स्वराज शब्दः। स्वराट् स्वराजौ स्वराजः, राट् राजौ राजः, सम्राट् इति भवति। तद्वत् स्वराट् इति। अर्थेष्वभिज्ञः स्वराट्। इदानीम् अयं सर्वविषयकज्ञानवान् इत्येतत् कथम् इति पृष्टे स्वराट् सुप्रकाशः इत्युक्तम्। अपि च अयं सर्वं जानाति इत्यस्य ज्ञापनाय उत्तरत्र हेत्वन्तरं दीयते। तेने ब्रह्म हृदाय आदि कवये इति एकं वाक्यं। यः इत्यस्ति तेने ब्रह्म हृदा यः आदि कवये हृदा ब्रह्म तेने तं सत्यं परं धीमहि। अत्र यच्छब्दः आगच्छति चेत् तच्छब्दः स्थापनीयः। यः हृदा आदि कवये ब्रह्म तेने तं सत्यं परं धीमहि। यः यादृशः अयं परमात्मा आदिकवये चतुर्मुख ब्रह्मणे ब्रह्म वेदं तेने उपदिदेश। कथम् उपदिदेश? हृदा उपदिदेश। हृदा नाम स्नेहेन इत्यर्थः। हृदयपूर्वकं मनःपूर्वकं स्नेहेन यः उपदिदेश तं सत्यं परं धीमहि। अत्र किमुच्यते? अयं नारायणः सत्यः चतुर्मुखब्रह्माणं प्रति ब्रह्मोपदेशं चकार। ब्रह्म नाम वेदः, वेदस्य उपदेशं चकार इति अत्र भवति। सामान्यतः पिता पुत्रस्य ब्रह्मोपदेशं करोति। पुत्रस्य ब्रह्मोपदेश उपनयनम् इत्युच्यते। गायत्रीमन्त्रस्य उपदेशः ब्रह्मोपदेशः इत्युच्यते। एवं सन्यासिनां प्रणवमन्त्रस्य उपदेशः ब्रह्मोपदेशः इत्युच्यते। ब्रह्म नाम वेदः अथवा वेदमाता गायत्री ब्रह्म इति शब्देन कथ्यते। ब्रह्मचारी इति वदन्ति खलु एते सर्वे छात्राः ब्रह्मचारिणः। ब्रह्मचारिणः नाम ब्रह्म नाम वेदः, चरणं नाम अध्ययनं, चरगतिभक्षणयोः इति धातुः। गत्यर्थाः ज्ञानार्थाः भवन्ति। अतः वेदानां चरणं यैः क्रियते तादृशस्वभावः येषु वर्तते ते ब्रह्मचारिणः भवन्ति। तथा च ब्रह्मचारी नाम ब्रह्मणि वेदे चरणम् अध्ययनं येषां स्वभावः अस्ति ते ब्रह्मचारिणः इति। अतः ब्रह्म नाम वेदः, शब्दब्रह्म इति उच्यते वेदस्य। न केवलं वेदः ब्रह्म, वेदेन प्रतिपाद्यम् अपि ब्रह्म। वेदप्रतिपाद्यस्य परमात्मनः अपि ब्रह्म इति नाम। तत्तु परब्रह्म, इदं तु शब्दब्रह्म। कुतः चेत् ब्रह्मशब्दस्य कोऽर्थः? बृहत्वात् ब्रह्म इत्याहुः। बृहदातोः मनि प्रत्यये ब्रह्मन् इति शब्दः निष्पद्यते। अतः ब्रह्मन् नाम बृहत्, पूर्णं, व्याप्तम्, अनन्तगुणपूर्णम् इति पूर्णम् इत्यर्थः ब्रह्मशब्दस्य। ब्रह्म यदि पूर्णः अर्थात् परमात्मा यदि पूर्णः तर्हि तस्य प्रतिपादनाय शब्दः अपि अनन्तः एव भवेत्। अनन्तस्य प्रतिपादनाय अल्पः शब्दः कथं समर्थः भवति? तस्य अल्पीयांशं गुणम् एव अल्पः शब्दः प्रतिपादयेत्। अतः यदि परमात्मा बृहद् वर्तते तर्हि तत्प्रतिपादकशब्दराशिरपि बृहद् स्यादेव। अतः शब्दः अपि ब्रह्मस्वरूपं प्राप्नोति। बृहत् वेदस्य लिमिटेशन् नास्ति, वेदस्य इयत्ता नास्ति। अनन्ता वै वेदाः इति यजुर्वेदे एकं वाक्यं वर्तते। अतः वेदानाम् अनन्तत्वात् वेदस्यापि ब्रह्म इति नाम, परमात्मनः अनन्तत्वात् ब्रह्मणः परमात्मनः अपि ब्रह्म इति नाम। प्रकृते अत्र ब्रह्म नाम वेदः इत्यर्थः। यतः ब्रह्म तेने, तेने नाम तनुविस्तरणे, विस्तारो नाम उपदेशः। अत्र ब्रह्म तेने, तेने इति तु लिट्लकारः।
तेने तेनाते तेनिरे तेनिशे तेनाथे तेनिद्वे तेने तेनिवहे तेनिमहे चक्रे इतिवत् चक्रे चक्राते चक्रिरे इतिवत् तेने तेनाते तेनिरे तनुविस्तारे इति धातुः तनुते इति लट् भवति तनुते तन्वाते तन्वते इति अत्र लिट्लकारे तु तेने तेनाते तेनिरे इति भवति तथा च ब्रह्म तेने ब्रह्म उपदिदेश ब्रह्म इति द्वितीया विभक्ति एकवचनं ब्रह्म ब्रह्मणि ब्रह्माणि ब्रह्म ब्रह्मणि ब्रह्माणि इति द्वितीया विभक्तौ अपि ब्रह्म इत्येव भवति तत् अतः ब्रह्म तेने नाम ब्रह्म परमात्मानम् अथवा परब्रह्म वेदं तेने उपदिदेश अथवा ब्रह्म इत्यनेन परमात्मा स्वीक्रियते चेत् ब्रह्म परमात्मानं तेने विस्तृततया ज्ञापितवान् नाम उपदिदेश परमात्मानं वेदद्वारा उपदिदेश इत्यर्थः परमात्मविषये ज्ञानं प्रापितवान् इत्यर्थः कं प्रति ब्रह्म तेने आदिकवये आदिकविः कः आदिकविः चतुर्मुखः कविः नाम ज्ञानी इत्यर्थः कविशब्दस्य ज्ञानी इत्यर्थः कुत इति चेत् कोशेऽपि वर्तते उशनाभार्गवकविः इत्यत्र शुक्राचार्यस्य कवि इति नाम अस्ति कविः इति ज्ञानिनः शब्दः कुतः इति चेत् अयं शब्दः कुशब्दे इति धातुः कुशब्दे कवयति इति कविः नाम शब्दं करोति इति कविः इत्यर्थः कवति अथवा कवयति इति कविः कवयति नाम कोऽर्थः शब्दं करोति इति तर्हि आनकदुन्दुभिः प्रभृतिः अपि कविः भवेत् खलु शङ्खः अपि कविः भवेत् शब्दं करोति इति नाम कवयति इति कविः यः शब्दं करोति सः सर्वोऽपि कविशब्दाभिधेयः न भवति असाधारण्येन निर्देशाः भवन्ति इति एकः न्यायः असाधारण्येन निर्देशाः भवन्ति नाम शब्दस्य अर्थः तत्र अस्ति प्रवृत्तिनिमित्तम् अस्ति इत्येतावता शब्दः तत्र न प्रयुज्यते तत्र असाधारण्यम् अपेक्षितम् असाधारण्ये सति तत्र रूढिः भवति मनुष्यः इति शब्दः अस्ति मनु शब्दस्य अर्थः कः मनु अवबोधने नाम ज्ञानम् इत्यर्थः तथा च मनुष्यशब्दः कुत्र प्रवर्तते चेत् यत्र ज्ञानमस्ति अवबोधः अस्ति तत्र मनुष्य इति शब्दः भवति शुनकादीनामपि यद्यपि अवबोधः अस्ति यतः दण्डस्य धारणे सति ओ एषः मां ताडयति इति पलायते तथा तस्यापि ज्ञानमस्ति खलु परन्तु मनुष्य इति शब्दः कुतो नास्ति असाधारण्येन ज्ञानं यत्र अस्ति तत्रैव मनुष्यशब्दस्य प्रयोगः तत्र असाधारण्येन ज्ञानं नास्ति अस्मासु पितृभिः यत् ज्ञातमासीत् तदपि इदानीम् अस्माभिः तच्छब्दद्वारा अस्माकं ज्ञानमस्ति वेदाध्ययनेन धर्माधर्मादेः देवस्य स्वर्गस्य मोक्षस्य नरकस्य सर्वस्यापि ज्ञानम् अस्माकमस्ति तस्य सर्वस्य ज्ञानं तस्य नास्ति तथा च एतादृशविवेकः असाधारण्येन ज्ञानं मनुष्ये एव वर्तते इति कृत्वा इममेव मनुष्यः इति वदन्ति अन्यत्र ज्ञानमस्ति चेदपि तत्र ज्ञानी इति शब्दः नास्ति मनुष्यः इति शब्दः नास्ति तद्वदत्रापि शब्दकरणं तावत् वाद्यादिषु वर्तते परन्तु ते कविशब्देन नोच्यन्ते असाधारणशब्दकर्तारः एव कवयः भवन्ति असाधारणशब्दो नाम कः यस्य प्रत्यक्षेण ज्ञातुं न शक्यते नाम इन्द्रियद्वारा ज्ञातुं न शक्यते तर्केणापि अनुमानेनापि ज्ञातुं न शक्यते तादृशस्य विषये ये शब्दं कुर्वन्ति ते कवयः इदानीं प्रत्यक्षेण यद् ज्ञायते तद्विषये सामान्यः बालः अपि वदति इदं पुस्तकमस्ति लेखनी अस्ति लेखन्या रक्तं लिख्यते लेखन्या नीलं लिख्यते लेखन्या कृष्णं लिख्यते इति सर्वं सः वदति प्रत्यक्षेण यद् दृश्यते तत्सर्वं वदति परन्तु ईश्वरस्य विषये अध्यात्मविषये यः वदति प्रत्यक्षेण न ज्ञायते नापि तर्केण ज्ञातुं शक्यं परन्तु केवलम् अनुभववेद्यं सः वदति खलु सः कविः भवति अतः ज्ञानिनः कवयो भवन्ति कविशब्दस्य ज्ञानी इत्यर्थः इदानीम् अस्माभिः कविः इत्युक्ते कीदृशं काव्यं लिखितवान् काव्यलेखने कविः इति व्यवहारः क्रियते लोके शास्त्रेषु न तथा नास्ति गणानां त्वा गणपतिं हवामहे कविं कावीनामुपमश्रावस्तम कविं कवीनां कविः नाम ज्ञानिनां मध्ये महाज्ञानी इत्यर्थः कविः इति वेदे ज्ञानी इत्यर्थे एव कविशब्दः वर्तते अतः अत्रापि आदिकविः नाम कः
प्रथमज्ञानी भगवतः विषये प्रथमं ज्ञातवान् कः भगवतः प्रथमपुत्रः भगवतः प्रथमपुत्रः इत्युक्ते नाभिकमलात् जातः चतुर्मुखः अतः चतुर्मुखः अत्र आदिकविः अनन्तरं रुद्रः जायते अनन्तरम् अनेके देवाः जायन्ते ते सर्वेपि अनन्तरं कवयः भवन्ति प्रथमं कविः आदिकविः नाम अत्र रुद्रः एषः ब्रह्मा भवति चतुर्मुखः भवति अतः आदिकवये इति चतुर्थी विभक्ति कविः कवि कवयः कविं कवि कवि कविना कविभ्यां कविभिः कवये कविभ्यां कविभ्यः हरये इति कवये ब्रह्म तेने आदिकवये चतुर्मुखाय ब्रह्म वेदं तेने उपदिदेश अयं नाभिकमले जातः चतुर्मुखः परमात्मा तावत् शेषशायी वर्तते शेषशायी सन् चतुर्मुखस्य चतुर्षु वदनेषु विद्यमानसु अष्टसु कर्णेषु एतस्य वेदगानम् अभूत् वेदं श्रुत्वा सः प्रथमतः वेदं जग्राह तत्रापि चतुर्षु मुखेषु ऋग्वेद यजुर्वेद सामवेद अथर्ववेदाख्य वेदचतुष्टयं सः जग्राह अतः सः वेदगर्भः अभूत् इत्यादि पुराणेषु उत्तरत्र पठ्यते उत्तरत्र तृतीये स्कन्धे उच्यते अतः अर्थः कः जातः यः अयं सत्यः आदिकवये प्रथमज्ञानिने चतुर्मुखाय ब्रह्म वेदं तेने उपदिदेश कथम् उपदिदेश हृदा हृदा इति तृतीया विभक्तिः हृत् हृदि हृन्दि हृत् हृदि हृन्दि हृदा हृद्भ्यां हृद्भिः हृदा इति तकारान्त हृत् शब्दस्य तृतीया एकवचनं हृदा नाम स्नेहेन हृदयपूर्वकं हृदयेन हृदयेन उपदिदेश हृदयेन नाम प्रीतिपूर्वकम् उपदिदेश यतः सः एतस्य ज्येष्ठसुतः ज्येष्ठसुतस्य अपि च विशिष्टज्ञानी वर्तते ज्ञानी प्रियतमः इति अस्य वचनमस्ति परमात्मनः अतः प्रियतमाय चतुर्मुखाय स्वयं वेदं यः उपदिदेश तादृशं सत्यं परं जीवे एतेन किं ज्ञापितम् अयं सर्वज्ञः यतः सर्वज्ञकल्पः अयं चतुर्मुखः अपि एतस्य शिष्यः एतेन ज्ञानं स्वीकृतवान् यदा सर्वज्ञाय ज्ञानं ददाति सः ततोपि विशिष्टज्ञानी स्यात् खलु अतः परमात्मा अर्थेष्वभिज्ञः कुतः तेने ब्रह्म हृदय आदिकवये अर्थेष्वभिज्ञत्वस्य उपपादनाय इदमस्ति अपि च वेदादि सकलं शास्त्रम् एतस्मादागतं शास्त्रयोनित्वात् इति ब्रह्मसूत्रस्य अर्थनिरूपणाय इदमस्ति अयं शास्त्रयोनित्वात् इत्यस्य अर्थद्वयमस्ति एवं शास्त्रेणैव एतस्य ज्ञानं भवति इति एकः अर्थः शास्त्रादिकम् एतेन निष्पन्नम् इति अपरः अर्थः मुख्यः अर्थः शास्त्रं योनि ज्ञप्तिकारणं यस्य इति एतस्य ज्ञानं शास्त्रात् भवति इति एकः अर्थः शास्त्रं सर्वम् एतस्मादेव निष्पन्नम् इति द्वितीयः अर्थः तादृशे अर्थे तेने ब्रह्म हृदय आदिकवये इति वाक्यमस्ति अर्थेष्वभिज्ञस्वराट् तेने ब्रह्म हृदय आदिकवये मुह्यन्ति यं सूरयः अत्र यं परमात्मानं योऽयं जगत्कर्ता परमात्मा वर्तते तं प्रति सूरयः ज्ञानिनः अपि मुह्यन्ति मोहं प्राप्नुवन्ति नाम परमात्मविषये अनेकेषाम् अन्यथा ज्ञानम् अस्ति इति इदं वाक्यं वदति एतद्विषये मोहः सर्वेषां भवति येनं सर्वे मुह्यन्ति मुह्यन्ति इति कुत्र प्रयोगः क्रियते तत्र रज्जुरस्ति सायङ्काले कूपस्य सन्निधिं गच्छामि तत्र एका रज्जुरस्ति रज्जुः नाम रोप् रज्जुरस्ति तादृशरज्जुः वातस्य आगमनकाले एवं चलति सर्पः इति अहं जानामि यतः सायङ्कालः विशिष्य प्रकाशः तत्र नास्ति तमः अल्पीयः तमः वर्तते तत्र सर्पः इति अहं जानामि तदा तत्र मम पिता साकं भवति सः वदति भोः त्वं मुह्यसि तव मोहः जातः सः न सर्पः सा रज्जुः इति वदति अत्र मोहः नाम अन्यथा ज्ञानम् इत्यर्थः तथा च यं प्रति सूरयः मुह्यन्ति यम् एतादृशम् अर्थेष्वभिज्ञम् एतादृशं ब्रह्मोपदेशकम् एतादृशं
सर्वज्ञम् एतादृशं स्वराजं नाम स्वतन्त्रं परमात्मानं यश्च जगज्जन्मादिकर्ता तादृशं परमात्मानं प्रति जनाः मुह्यन्ति। न केवलं सामान्यजनाः मुह्यन्ति, सूरयः। सूरिशब्दः ज्ञानिवाची। सूरिः नाम पंडितः इत्यर्थः। विद्वान् विपश्चित् दोषज्ञः इत्यादि अमरकोशे सूरिशब्दः विद्वान् इत्यर्थे अस्ति। तदा सूरयः नाम ज्ञानिनः। तेऽपि ज्ञानिनः येनं परमात्मानं प्रति मुह्यन्ति नाम अन्यथा जानन्ति। तथा च परमात्मनः विषये अनेके विभिन्नाः वादाः वर्तन्ते। साक्षात् परमात्मा वास्तवरूपेण यथा वर्तते तथैव शास्त्रेषु सर्वत्र पठ्यते इति नास्ति नियमः। विभिन्नक्रमेण अपि पठ्यते। तत्र कारणं मोहः, परमात्मनः विषये मोहः वर्तते। किमर्थमिदमुक्तम् इति चेत् परमात्मा एवम् एवम् इति इदानीं यद् विशेषणं दत्तं, एतेन अस्माकं परमात्मा ज्ञातः इति अहङ्कारः अस्मासु मा भवति। परमात्मा एतावदेव अर्थेष्वपि ज्ञः, स्वराट् जन्माद्यस्य यतः इतरतः अन्वयादपि तं ज्ञातुं शक्नुमः। एतावदेव न परमात्मा। तद्विषये ज्ञानिनामपि मोहो भवति। तत्र मोहस्य कारणं किम् इति चेत् तस्य अवताररूपाणि एव कारणानि। मूलतः भगवान् कृष्णरूपेण अवततार। कृष्णरूपेण तद्विषये महान् आक्षेपः। सः गोपीजनजारः, सः नवनीतचोरः, सः तथा कृतवान् एवं कृतवान्, सः कुरुक्षेत्रयुद्धस्य मूलं कारणं, परस्परं सहोदरयोः मध्ये युद्धस्य कारणम् अयमेव भवति। युद्धेपि भीष्मद्रोणादीन् जघान। भीष्मद्रोणादयः तावत् प्रामाणिकतया युद्धं चक्रुः, परन्तु कृष्णः तान् वञ्चनाद्वारा नाशितवान् इत्यादि अनेके आक्षेपाः भगवति विषये। रामावतारः अभूत्। रामः वालिनं पृष्ठतः स्थित्वा जघान, दोषं चकार। अन्ते सीतायाः परित्यागमपि चकार। एतस्य पतित्वमपि तादृशं नास्ति। एवं रीत्या आक्षेपः। किमर्थं भगवान् तथा कृतवान् इति विमर्शः क्वचित् पण्डितानामपि न भवति। ते आक्षिपन्ति भगवन्तं, मुह्यन्ति यं सूरयः। ज्ञानिनः अपि तद्विषये किमर्थम् एवं कृष्णः चकार, एवं न कर्तव्यमासीत्, अयमेकः कृष्णस्य विषये दोषः इति चिन्तयन्ति। पण्डिताः मुह्यन्ति। तादृशमोहजनकं कर्म परमात्मा करोति। कदाचित् रुक्मिण्याः विवाहः जातः। तदनन्तरं रुक्मिणी कृष्णस्य द्वेषी अभूत्। रुक्मिण्याः भ्राता। रुक्मिणः पुत्री आसीत् रुक्मवती इति। तां रुक्मवतीं एषः श्रीकृष्णस्य पुत्रं विवाहयामास। रुक्मिणः पौत्री आसीत्। तां प्रति अनिरुद्धं प्रति ददौ एषः रुक्मी इति दशमस्कन्धे आगच्छति। यदा रुक्मिणः पौत्र्याः विवाहः जातः, श्रीकृष्णस्य पौत्रेण साकं विवाहः यदा जातः, तदा बलरामः रुक्मिणं जघान। तत्र द्यूतक्रीडा प्राचलत्। तत्र रुक्मी किञ्चित् अन्याय्यं चकार। क्रुद्धः बलरामः स्वस्य हलेन तं नाशितवान्, मारयामास। एवं स्थितिरभवत्। एतादृश्यां स्थितौ कृष्णम् आगत्य सर्वे जनाः पप्रच्छुः। तत्र मन्त्री प्रभृतयः, मन्त्रिणः, एतस्य मन्त्रिणः तेऽपि सर्वे आगत्य पप्रच्छुः, भवतः अभिप्रायः कः? अत्र बलरामः दोषी वा रुक्मी दोषी वा? कस्य दोषः? एवं बलरामः चकार, किं समर्थयसे उत निराकरोषि इति प्रश्नं चक्र। तत्र कृष्णः अवादीत्, नाब्रवीत् साध्वसाधु वा। अयं साधु इदं कर्म बलरामकृतं साधु इत्यपि न अवादीत्। बलरामकृतम् इदं कर्म असाधु इत्यपि न अब्रवीत्। नाब्रवीत् साध्वसाधु वा। रुक्मिणी बलयो राजन् स्नेहभङ्गभयाद् हरिः इति। किमर्थं साधु इति नोवाच इति चेत्, यदि बलरामः यत् कृतवान् तत् साधु इति वदामि तर्हि स्वस्य पत्नी रुक्मिणी वर्तते। सा रुक्मिणी कदाचित् पृच्छेत्, मम भ्रातरं तव भ्राता जघान, इदं साधु खलु इति कदाचित् पृच्छति चेत् किम् उत्तरं दातव्यं? पत्न्याः भ्रातरं
स्वस्य भ्राता नाशयति मारयति चेत् इदं साधु इति कथं वक्तुं शक्यते? साधु इति करोमि वदामि चेत् तर्हि कथं रुक्मिण्या सह संसारः कर्तुं शक्यते इति साधु इति नोवाच। असाधु इति कुतः नोवाच? अयं भ्राता वर्तते बलरामः, भ्रातुः कर्म असाधु इत्युक्त्वा बलरामेण सह जीवनम् अनन्तरं कथं? तर्हि अत्र कृष्णः वास्तवं न पश्यति, जीवनं पश्यति इति भावः भवति सर्वेषाम्। एषः केवलं राजकारणि, कपटनाटकसूत्रधारी इत्यादि शङ्का जायते। तस्य शङ्का, तस्याः शङ्कायाः उत्तरं पण्डिताः एव जानीयुः वस्तुतः, परन्तु पण्डितानामपि कदाचित् शङ्का जायते तस्य विषये। अतः मुख्यतः ये अयं श्लोकः कृष्णस्य विषयमेव वक्ति, समग्रोऽयं श्लोकः मुह्यन्ति यं सूरयः। यतः कृष्णस्य कथां प्रति खलु भागवतं प्रवृत्तमस्ति मुख्यतः, अतः मुह्यन्ति यं सूरयः इति कृष्णस्य विषये एव कथा। जन्माद्यस्य यतः अन्वयादितरतः इत्यपि कृष्णस्यैव कथा। इदानीम् अन्यथा एव अर्थः, जन्म आद्यस्य यतः इति पदच्छेदः। जन्म आद्यस्य यतः अन्वयात् इतरतः इति अन्यः अर्थः। इदानीम् आद्यः नाम कृष्णः, आदौ भवः नाम मूलरूपी परमात्मा। आद्यस्य यतः जन्म, अयं मूलरूपी परमात्मा कुत्र जन्म प्राप्तवान्? कारागारे मथुरादेशे, मथुरापट्टणे सः जैल् मध्ये नाम कारागारे तस्य जन्म अभवत्। ततः अन्वयात् इतरतः, इतरतः नाम गोकुलं प्रति सः अन्वयात् अगच्छत्। अत्र अन्वयात् नाम अन्वयशब्दस्य पञ्चमी विभक्तिः न, अयात् अयाताम् अयुः, अयाः अयातम् अयात, अयाम् अयाव अयाम इति या प्रापणे धातोः लङ्लकारः। अन्वयात् नाम गतवान्, अगच्छत् इत्यर्थः। आद्यस्य मूलरूपी परमात्मनः जन्म उत्पत्तिः यतः यत्र अभूत्, कुत्र? मथुरानगरे अभूत्। ततः इतरतः अन्यप्रदेशं प्रति, अन्यं प्रदेशं प्रति नाम गोकुलं प्रति अन्वयात् अगच्छत्। अयम् अर्थेष्वभिज्ञः, कृष्णस्य विषये अर्थेष्वभिज्ञः इति तु बहु दीर्घं प्रवचनं कर्तुं शक्यते खलु उत्तरत्र। सः महाज्ञानी आसीत् इति सुभद्रायाः विवाहविषयेपि ज्ञातुं शक्यते। सर्वत्र अर्थेष्वभिज्ञः। अयं स्वराट् श्रीकृष्णः अन्यस्य निर्देशं न पालयति, स्वयमेव। कदाचित् बलरामः मम अनुजः मदुक्तक्रमेण त्वया जीवनं कर्तव्यमिति चिन्तयति चेत् एतदुक्तक्रमेणैव बलरामस्य जीवनम् अभवत्। सुभद्रायाः विवाहः दुर्योधनेन साकं भवेदिति चिन्ता तस्य आसीत्, परन्तु कृष्णस्य चिन्ता एव सर्वत्र प्रवर्तते खलु। एवम् अतः अयं स्वराट् अन्येन नियम्यः न भवति, सर्वत्रापि अन्यनियामक एव एषः। अर्थेष्वभिज्ञः स्वराट् तेने ब्रह्म हृदाय आदिकवये। अयम् आदिकविः नाम इन्द्रः, अर्जुनः। अर्जुनः देवेषु आदिकविः, देवेन्द्रः सः। तस्य ब्रह्म नाम सर्वोपनिषदां सारभूतं भगवद्गीतास्वरूपं ज्ञानं तेने नाम उपदिदेश। हृदा, हृदा नाम प्रीतिपूर्वकं, प्रीतिपूर्वकम् उपदिदेश। मुह्यन्ति यं सूरयः, तादृशं परमात्मानं प्रति सूरयः मुह्यन्ति। अयं गीताम् उपदिशति, स्वयं तु अन्यथा एव आचरति इत्येवं चिन्तयन्ति। तस्य स्वरूपं ज्ञातुमेव न शक्यते, तादृशस्वरूपम् अस्ति श्रीकृष्णस्य इत्यपि एतस्य व्याख्या भवति। मूलरूपी परमात्मानं प्रत्यपि अयं श्लोकः भवति। अत्र ग्रन्थप्रतिपाद्य अष्टमावतारभूतकृष्णरूपं प्रत्यपि अयं श्लोकः भवति। मुह्यन्ति यं सूरयः इतः परं तेजो वारिमुदां यथा विनिमयः यत्र त्रिसर्गः। एनम् एकं विषयम् उक्त्वा अद्य समापयामि। अत्र त्रिसर्गः वर्तते। त्रिसर्गः, सर्गः नाम सृष्टिः खलु। त्रिसर्गः नाम त्रिविधसृष्टिः। त्रिविधसृष्टिः, सर्गः नाम सृष्टिः इति प्रसिद्धिः, सर्गः नाम सृष्टिः। त्रिविधसृष्टिः का? एकं जडस्य सृष्टिः, अपरा जीवस्य सृष्टिः, तृतीया ईश्वरस्य सृष्टिः, परमात्मनः सृष्टिः। अत्र परमात्मनः सृष्टिः नाम अवताररूपाणि। परमात्मा मत्स्यकूर्म वराह नरसिंह वामन परशुरामादिरूपेण स्वात्मानं सृजति। तथा स्वात्मानं सृजति, तदात्मानं सृजाम्यहम् इति वदति खलु। स्वात्मानं सृजाम्यहम् इति वदति खलु। परमात्मनः सृष्टिः नाम अवताररूपाणि इत्यर्थः। जीवस्य सृष्टिः नाम जीवस्य शरीरप्राप्तिः
न तु जीवः अविद्यमानः उत्पद्यते। जीवः अनादिनित्यः। अनादिभूतस्य जीवस्य कर्मानुसारं शरीरप्राप्तिः या भवति सा एव जीवसृष्टिः इत्युच्यते। जडसृष्टिर्नाम विद्यमानायाः प्रकृतेः सकाशात् जडस्य भूमि जल तेजो वायु आकाशादीनां सृष्टिं करोति परमात्मा। एवं सृष्टिः त्रिविधा भवति। जडसृष्टिः अविद्यमाना सृष्टिः, पूर्वं नासीत्, लयकाले सर्वं नष्टमासीत्। नष्टस्य तस्य निष्पत्तिः। यथा कुलालः अविद्यमानम् एव घटं विद्यमानैः मृत् जलादिभिः निर्माति, तद्वत् निर्माति। इदानीं घटनिर्माणं कथं कर्तव्यं? तस्य पूर्वं कानिचन वस्तूनि अपेक्षितानि। एवं कृत्वा घटः न भवति खलु। मृत् अपेक्षिता, तस्य जलम् अपेक्षितम्, अनन्तरम् अग्निः तेजः अपेक्षितम्, अथवा सूर्यस्य किरणानि तेजः। यदि न भवति तर्हि घटः कथं निष्पद्यते? घटस्य निष्पत्त्यर्थं पृथिवी अपु तेजांसि एतत्त्रयम् अपेक्षितं खलु। तेजो वारि मृतां विनिमयः खलु एषः घटः नाम। तेजः नाम अग्निः, वारि नाम जलं, मृत् नाम मृत्तिका। तेजो वारि मृदां विनिमयः एव घटः खलु। घटो नाम न केवलं मृदा घटः भवति, वारि अपेक्षितं। मृज्जलाभ्यामेव घटः न भवति, तस्य शुष्कता अपेक्षिता भवति। शुष्कीकरणाय अग्निः अपेक्षिता, तेजः अपेक्षितं। तथा च तेजोवारिमृदां समवायः खलु घटः। एवमेव तेजोवारिमृदां यथा विनिमयः तद्वत् अत्र त्रिसर्गः। त्रिसर्गः नाम त्रिविधसृष्टिः। तत्र तेजोविनिमयवत् ईश्वरसृष्टिः, वारिविनिमयवत् जीवसृष्टिः, मृद्विनिमयवत् जडसृष्टिः। नाम मृद्विनिमयो नाम मृदा घटनिष्पत्तिः, मृदा शरावनिष्पत्तिः, मृदा कुम्भनिष्पत्तिः, मृदा इष्टिकानिष्पत्तिः, मृदा भित्तिनिष्पत्तिः। तद्वदेव प्रकृतिं स्वीकृत्य प्रकृत्या एषः पृथिवी जला तेजो वायु इत्यादीनां निर्माणं करोति। मृद्विनिमयवत् जडसृष्टिः भवति, अविद्यमानस्य सृष्टिः। वारिविनिमयवत् जीवसृष्टिः नाम वारिणि जलमस्ति चेत् जले अस्माकं प्रतिबिम्बदर्शनं भवति। आकाशे एकः सूर्यः अस्ति चेत् जले एकं पाषाणं यदि पातयामः तर्हि अनेकेषु तरङ्गेषु अनेके सूर्याः दृश्यन्ते, प्रतिबिम्बः। तथा च प्रतिबिम्बवत् जीवसृष्टिः इति। परमात्मा बिम्बः, जीवाः प्रतिबिम्बाः। तद्विषये उत्तरत्र बिम्बप्रतिबिम्बभावनिरूपणावसरे चिन्तयामः। प्रतिबिम्बवत् जीवसृष्टिः इति निरूपणाय वारिविनिमयवत् इत्युक्तम्। तेजोविनिमयवत् ईश्वरसृष्टिः। तेजोविनिमयः इत्युक्ते एकं दीपम्, एकः दीपः भवति, तेन दीपेन पञ्चदीपाः प्रज्वालिताः, तैः शतशः दीपाः प्रज्वालिताः। एकेन दीपेन अनेके दीपाः निष्पन्नाः, परन्तु प्रथमः दीपः अल्पीयान् न्यूनः जातो वा? तस्मिन् दीपे क्षीणता कापि जाता नैव। सः दीपः यथा पूर्णः तेन जाताः सर्वेपि दीपाः पूर्णाः। पूर्णम् अधः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, एवं क्रमेण अस्ति। परमात्मा मूलरूपी दीपसदृशः। तस्मात् दीपात् अनेके दीपाः पूर्णाः एव यथा प्रदीपन्ते, तद्वत् परमात्मनः सकाशात् रामकृष्णवेदव्यासादयः अनेकानि रूपाणि अत्र पुनः प्रदीप्ताः भवन्ति, येषु मूलरूपात् अवताररूपे यः कोऽपि व्यत्यासः नास्ति, न्यूनता नास्ति इति ज्ञापनाय तेजोविनिमयः इत्युक्तम्। वारिविनिमयः इति प्रतिबिम्बत्वज्ञापनाय वारिविनिमयः इत्युक्तम्। विनिमयः नाम विनिमयो नाम अर्थद्वयम्। एकः विनिमयः इत्युक्ते इदानीं क्षीरं शर्करा डिकाक्षन् एतत्त्रयस्य विनिमयः। विनिमयः नाम मेलनम् इत्यर्थः। परस्परं मिक्स् करणं। तेजो वारि वृदां मिक्स् भवति चेत् घटः निष्पद्यते इति। तत्र विनिमयः नाम मिक्स्, मेलनम् इत्यर्थे विनिमयशब्दः अस्ति। अपि च विनिमयशब्दस्य सृष्टिः इति द्वितीयः अर्थः अस्ति। विनिमयशब्दस्य एतद् दत्त्वा तत् स्वीकरणम् इति तृतीयः अर्थः अस्ति। इदानीं मयि लेखनी अस्ति, भवत्सु पत्रिका अस्ति। मयि पत्रिका नास्ति, लेखनी केवलमस्ति। तदा अहं
येनां घटीं दत्वा पुस्तकं स्वीकरोमि चेत् विनिमयः इति चेत् किञ्चित् दत्वा किञ्चित् स्वीकारः अत्र विनिमयः कृतः अयं विनिमयः लोके व्यवह्रियते तादृश एक्स्चेञ्ज् इत्यर्थे विनिमयशब्दः वर्तते अत्र विनिमयशब्दः एक्स्चेञ्ज् इत्यर्थे नास्ति परस्परमेलनम् इत्यर्थे सृष्टिः इत्यर्थे च विनिमयशब्दः वर्तते तेजोविनिमयः नाम तेजसां सृष्टिः वारिविनिमयः नाम वारिणी सृष्टिः जले सृष्टिः एवं मृदां विनिमयः इति चेत् मृदा सृष्टिः मृदां विनिमयः मृदां विकारः इत्यर्थे अस्ति तथा तेजो वारिमृदां यथा विनिमयो भवति तद्वत् अत्र त्रिसर्गः भवति अयं त्रिसर्गः त्रिविधसृष्टिः यथा तेजो वारिमृदां विनिमयः यथा तेजो विनिमयः तथा ईश्वरसृष्टिः यथा वारिविनिमयः तथा जीवसृष्टिः यथा वा मृदां विनिमयः तद्वत् जडसृष्टिः इत्येवं सृष्टेः स्वरूपज्ञापनाय मया संक्षेपेण उक्तः एतद्विषये इतोपि अल्पः विषयः उच्यते चेत् स्फुटता भवति श्वः तद्वदामः अथापि इदानीं शब्दस्य अर्थः एवमस्ति तेजोविनिमयवत् ईश्वरसृष्टिः वारिविनिमयवत् जीवसृष्टिः मृदां विनिमयवत् जडसृष्टिश्चेति त्रिसर्गः लोके वर्तते अयं त्रिसर्गः किमर्थं कृतः त्रिविधसृष्टिः परमात्मना एव क्रियते परमात्मा एतादृशत्रिविधसृष्टिं किमर्थं कृतवान् किं कारणं तत्र प्रयोजनं किम् इति चेत् यत्र त्रिसर्गो मृषा यत्र परमात्मनः विषये त्रिसर्गः अयं त्रिविधः सृष्टिः मृषा प्रयोजनरहितः परमात्मनविषये एतस्य प्रयोजनं नास्ति परमात्मा किञ्चित् प्रयोजनम् उद्दिश्य जगतः सृष्टिं न चकार नाम जगतः सृष्ट्या परमात्मनः किमपि अनवाप्तम् आप्यते इति नास्ति पूर्वम् अलब्धं किञ्चित् लभ्यते इति नास्ति तर्हि सः निष्कारणं सृष्टिं करोति वा इति चेत् यत्र त्रिसर्गो मृषा नाम भगवतः विषये त्रिविधसृष्टिः व्यर्था भगवतः विषये व्यर्था परन्तु लोकस्य विषये सप्रयोजनम् इदानीम् अहं तस्मै बहु दुःखी वर्तते तं प्रति किञ्चित् ददामि एतेन मम किं प्रयोजनं मम किमपि प्रयोजनं नास्ति तस्मै प्रयोजनमस्ति इति अहं दत्तवान् तथा च अन्यस्मै प्रयोजनं भवति इति यः कर्म करोति सः श्रेष्ठः स्वस्मै प्रयोजनं भवति इति यः कर्म करोति सः स्वार्थी परमात्मा तु स्वार्थेन न जगतः सृष्टिं चकार यतः यत्र त्रिसर्गो मृषा यत्र यस्य सत्यस्य विषये त्रिसर्गः अयं त्रिविधा एषा सृष्टिः मृषा प्रयोजनरहिता किन्तु लोकप्रयोजनाय इदं कृतवान् अत्र मध्यस्थगया श्वः उत्तरत्र पश्यामः कृष्णार्पणमस्तु धन्यवादः कोऽपि प्रश्नः अस्ति